निर्मानमोहाजितसङ्गदोषाः। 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 अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। गच्छन्त्यमूढाः पदमव्ययं तत्। गच्छन्त्यमूढाः पदमव्ययं तत्। गच्छन्त्यमूढाः पदमव्ययं तत्। निर्मानमोहाजितसङ्गदोषाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। गच्छन्त्यमूढाः पदमव्ययं तत्। निर्मानमोहाजितसङ्गदोषाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यः। न तद्भासयते सूर्यः। न तद्भासयते सूर्यः। न शशाङ्को न पावकः। न शशाङ्को न पावकः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। तद्धाम परमं मम। तद्धाम परमं मम। न तद्भासयते सूर्यः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। न तद्भासयते सूर्यः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु।